ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम शांति शांति शांतिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन च अद्य पुनरेकवारम् अस्माभिः परमपावनेऽस्मिन् श्रावणमासे कृष्णपक्षे द्वादश्यां सोमवासरे एतदनुसारं सेप्टेम्बर् मासस्य 11 दिनाङ्के 23-उत्तर-2000 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां पुनरेकवारं स्वागतं च कृत्वा मङ्गलाचरणपूर्वकम् एतस्य सुमङ्गलग्रन्थस्य वयं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः स्वगुरुं गोविन्दपादाचार्यं स्मृत्वा स्वगुरुं च नत्वा एतस्य विवेकचूडामणिरिति ग्रन्थस्य महत्वपूर्णान् विषयान् प्रतिपादयन्ति। अत्र अस्माभिः विविधानां विषयाणां चर्चा कृता वर्तते। तत्र कोशविषये अस्माकं चर्चा चलति। तत्र विज्ञानमयकोशः कदाचित् अस्माभिः अन्ते ज्ञातः। अतो नायं परात्मा स्याद् विज्ञानमयशब्दभाक् विकारित्वात् जडत्वाच्च परिच्छिन्नत्वहेतुतः दृश्यत्वात् व्यभिचारित्वान्नानित्यो नित्ययिष्यते। क्रमेण अयमपि कोशः आत्मा नास्ति इति व्यतिरेकपूर्वकं निषेधपूर्वकं भगवत्पादाः आत्मतत्त्वं सिद्ध्यन्ति। नवापञ्चकोशः इति निर्वाणषट्के तैः एकेनैव शब्देन तत्सिद्धं विहितं यत् अयम् आत्मा पञ्चकोशेभ्यः भिन्नः अस्ति।
अत्र इदानीम् एका चर्चा वर्तते। आनन्दमयकोशस्य अयम् आनन्दमयकोशः अपि आत्मा नास्ति इति उक्तं वर्तते। आत्मा पञ्चकोशविलक्षणः अस्ति इति उक्तमस्ति। आत्मनः बहूनि विशेषणानि सन्ति, किन्तु पूर्णरीत्या आत्मनः परिचयः प्राप्तव्यः अस्ति चेत् तत्र चत्वारि प्रमुखानि कारणानि सन्ति। येभ्यः कारणेभ्यः ज्ञातुं शक्यते यत् कोऽयमात्मा। तर्हि त्रिभिः शरीरैः भिन्नः आत्मा, पञ्चकोशैः भिन्नः आत्मा, अवस्थात्रय साक्षीभूतः आत्मा एवं सच्चिदानन्दस्वरूपः आत्मा इति चत्वारि विशेषणानि आत्मनः प्रतिपादितानि सन्ति। भगवत्पादैः एव प्रतिपादितानि सन्ति, किन्तु अत्र अयम् आत्मा पञ्चकोशविलक्षणः अस्ति। पञ्चानामपि कोशानां निषेधे युक्तितः श्रुतेः तन्निषेधावधिः साक्षी बोधरूपोऽवशिष्यते। आनन्दमयकोशः अपि आत्मा नास्ति। आनन्दमयकोशः तदानीम् अस्माभिः अनुभूयते यदा पूर्णतया वयं निद्रावस्थायां भवामः। पूर्णा निद्रा इति आनन्दमयकोशस्य एका अवस्था अस्ति। अहं सुखेन प्रास्वपम्, सुखपूर्वकं मया निद्रा लब्धा, एतादृशी अनुभूति आनन्दमयकोशस्य अस्ति। निद्रावस्थायां सर्वेपि समानाः भवन्ति। कश्चित् ज्ञानी भवति वा कश्चित् अज्ञानी भवति, काचित् नारी भवति वा कश्चित् नरः भवति, कश्चित् दरिद्रः भवति कश्चित् धनाढ्यः भवति, कश्चित् पर्यङ्के सुप्तः अस्ति कश्चित् भूमौ सुप्तः अस्ति, कश्चित् देशे अस्ति कश्चित् विदेशे अस्ति, कश्चित् सुखे अस्ति जागृतावस्थायां कश्चित् दुःखे अस्ति। जागृतावस्थायां भिन्नानि भिन्नानि शरीराणि, भिन्नानि भिन्नानि कार्याणि कुर्वन्ति, किन्तु निद्रावस्थायां ये प्राणिनः सन्ति, ये पशवः सन्ति, ये खगाः सन्ति, ये मनुष्याः सन्ति, तेषां सर्वेषामपि एका एव स्थितिः समाना भवति निद्रावस्थायां। कारणं निद्रावस्थायां सर्वेपि पूर्णतया अज्ञानिनः सन्ति। तदानीं पूर्ण अज्ञानस्य आनन्दः अस्माभिः अनुभूयते। इति कृत्वा आनन्दमयकोशः अपि आत्मा नास्ति। कारणं सा अनुभूतिः सर्वासु अवस्थासु न भवति, निद्रावस्थायामेव भवति। स्वप्नावस्थायाम् अपि कश्चित् सुखपूर्वकं वर्णनं करोति, कश्चित् दुःखपूर्णं वर्णनं करोति। विविधान् स्वप्नान् पश्यति, तर्हि स्वप्नेषु अपि सुखप्रदः प्रश्नः स्वप्नः भवति, दुःखप्रदः स्वप्नः अपि भवति। किन्तु निद्रावस्थायां या तृतीया अवस्था वर्तते, प्रथमा अवस्था अस्ति जागृतावस्था, यत्र अस्माकं पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि विषयैः सह मिलित्वा कार्यं कुर्वन्ति, सा जागृतावस्था वर्तते। स्वप्नावस्थायाम् अस्माभिः जागृतावस्थायां यत् श्रुतं यत् दृष्टं तद् वासनाजनितं यद् दृश्यं भवति, तद् दृश्यं यदा
अवलोक्यते तदानीं सा स्वप्नावस्था भवति। किन्तु तृतीयावस्था वर्तते निद्रावस्था। उपनिषत्सु चतुर्थायाः अपि अवस्थायाः वर्णनं वर्तते तुरीयावस्था। किन्तु अत्र आनन्दमयकोशस्य स्पष्टतायै अस्माभिः निद्रावस्थायाः एव अन्वयः कर्तव्यः भवति। नैवायमानन्दमयः परात्मा सोपाधिकत्वात् प्रकृतिर्विकारात् कार्यत्वहेतोः सुकृतक्रियाया विकार संघात समाहितत्वात् अयम् आनन्दमयकोशः अपि आत्मा नास्ति। कारणम् एतस्यापि कोशस्य केचन गुणधर्माः सन्ति, ये गुणधर्माः परिवर्तनशीलाः सन्ति। क्रमे क्रमे समये समये काले काले स्थाने स्थाने यत्र परिवर्तनम् आगच्छति तत् परिवर्तनमस्ति, शाश्वत गुणधर्मः नास्ति। यथा सत्, चित् एवं च आनन्दः इति त्रयः शब्दाः सन्ति। तत्र सत् वा सत्यम् इत्यस्य लक्षणं किं प्रदत्तम्? तर्हि सत्यस्य लक्षणं प्रदत्तमस्ति त्रिकालाबाधितं सत्यम्। त्रिषु कालेषु एकेनैव रूपेण यत्तिष्ठति तत् सत्यम् अस्ति। कालप्रभावः नास्ति। भूतकाले यत् स्वरूपमस्ति तत् स्वरूपं वर्तमानकाले नास्ति, वर्तमानकाले यत् स्वरूपमस्ति तत् स्वरूपं पुनः भविष्यत्काले नास्ति। चेत् अन्यत् किमपि भवितुमर्हति, किन्तु तत् सत्यं नास्ति। सत्यं तु त्रिकालाबाधितं भवति। सत्यं तु त्रिकालाबाधितं भवति। कालबाधा तत्र नास्ति। त्रितये काले यत् तिष्ठति तत् सत्यम्। परमात्मा भूतकालेऽपि आसीत्, वर्तमानेऽप्यस्ति, भविष्यत्कालेऽपि भविष्यति इति कृत्वा सत्यं, सत्यव्रतं, सत्यपरं, त्रिसत्यम्। त्रिसत्यम् इत्यस्य अर्थः तादृश एव भवति यत् त्रिषु कालेषु इदं तत्त्वम्, इदं ब्रह्म सत्यम् अस्ति। आनन्दमयकोशः अपि परिवर्तनशीलः अस्ति। कारणम् अयम् आनन्दमयकोशः अपि प्रकृतेः एकः विकारः अस्ति। पूर्वजन्मनां सुकृतैः यः आनन्दः लब्धः सः आनन्दमयकोशः भवति। प्राक्तजन्मनां पुण्यप्रतापेन, पुण्यफलोदयेन अयं कोशः निर्मितः भवति। तर्हि आनन्दमयकोशः अपि आत्मा नास्ति इति अस्माभिः पञ्चानामपि कोशानां निषेधे युक्तितः श्रुतेः अस्माभिः निषेधः कृतः। अस्माभिः नाम भगवत्पादैः यत् निषेधः कृतः। कः निषेधः कृतः? यत् एते पंचकोशाः आत्मनः भिन्नाः सन्ति। अत्र आत्मनः इति आत्मन् शब्दस्य पंचमी एकवचनं वर्तते। अयम् आत्मा पंचकोश विलक्षणः अस्ति। इदानीम् अस्माभिः तस्मिन् विषये काचित् यात्रा कर्तव्या वर्तते। वयं सावधानेन शृण्मः। योऽयम् आत्मा स्वयं ज्योतिः पंचकोश विलक्षणः अवस्थात्रय साक्षी सन्निर्विकारो निरञ्जनः सदानन्दः स विज्ञेयः स्वात्मत्वेन विपश्चिता। एवं प्रकारेण श्लोकः वर्तते। आदौ एतस्य श्लोकस्य वयं पदच्छेदं कुर्मः। यः अयम् आत्मा स्वयं ज्योतिः पंचकोश विलक्षणः अवस्थात्रय साक्षी सत् सन् वा निर्विकारः निरञ्जनः सदानन्दः सः विज्ञेयः स्वात्मत्वेन विपश्चिता इति पदच्छेदः।
अयम आत्मा स्वयं प्रकाशितः अस्ति। आत्मनः कानि विशेषणानि सन्ति तानि विशेषणानि ज्ञात्वा एव आत्मनः स्वरूपं ज्ञातुं प्रभवामः। कोऽयम् आत्मा? तर्हि प्रथमं विशेषणं वर्तते आत्मनः, अयम् आत्मा स्वयं ज्योतिः। स्वयं ज्योतिः नाम स्वयं प्रकाशितः अस्ति। स्वयं प्रकाशितः। अस्माकं वेदांत परंपरायां कश्चिदेकः महान् विद्वान् संजातः स्वयं प्रकाशानंद सरस्वती। अनेन महानुभावेन अद्वैत चिंता कौस्तुभाख्यः ग्रन्थः लिखितः। तस्मिन् ग्रन्थेव तस्य शिष्यभूतः अस्ति श्री महादेवानंद सरस्वतीः। तत्र तत्त्वानुसन्धानमिति एका टीका तत्र च विरचिता वर्तते। तर्हि सन्न्यस्त परंपरायां, सन्यासी परंपरायां इदम् एकं विशिष्टम् अभिधानं वर्तते, स्वयं प्रकाशानन्दः। आत्मनः एकं विशेषणं वर्तते, आत्मा स्वयं प्रकाशितः अस्ति। सूर्यः प्रकाशं ददाति, सूर्यः प्रकाशं ददाति, किन्तु स च प्रकाशः पूर्णतया सूर्यस्य नास्ति। सूर्यः अपि प्रकाशं प्राप्नोति कुतश्चित्, पश्चात् ददाति। भगवान् कथयति श्रीमद्भागवत महापुराणे, भगवद्गीतायामपि कथयति, यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। सूर्ये चंद्रमसि अग्नौ यह प्रकाशः अस्ति, यत्तेजः अस्ति, तत्तेजः मामकं विद्धि इति भगवान् भगवद्गीतायां कथयति। श्रीमद्भागवत महापुराणे तृतीय स्कंदे कथयति, सूर्यस्तपति मद्भयात्। सूर्यः मम भयात् तपति। कथनस्य बीजं सूर्ये अपि प्रकाशः केनचित् विभुना प्रदत्तः वर्तते, अतः तेन विभुना अयं प्रकाशितः अस्ति, नान्यथा स च प्रकाशः सूर्यस्य नास्ति, परमात्मनः अस्ति, विभोः वर्तते। किन्तु आत्मा स्वयं प्रकाशितः अस्ति। आत्मनः यत् तेजः अस्ति तत्तेजः स्वस्यैव वर्तते, अन्यस्य नास्ति, स्वस्यैव अस्ति इति कृत्वा प्रथमं विशेषणम् अत्र प्रदत्तम् अस्ति, यद् आत्मा स्वयं प्रकाशितः वर्तते इति एकं विशेषणम्। आत्मतत्त्वस्य चर्चा भवति इति कृत्वा वयम् आत्मना एव शृण्मः। द्वितीयं विशेषणम् अस्ति पंचकोशविलक्षणः। पंचकोशेभ्यः विलक्षणः पंचकोशविलक्षणः। अन्नमय कोशः, प्राणमय कोशः, मनोमय कोशः, विज्ञानमय कोशः, आनंदमय कोशः। एतेषां समेषां कोशानां यद्दायित्वं यत् कार्यमस्ति तस्मात् भिन्नः अयम् आत्मा वर्तते। तादृशः अयम् आत्मा पंचकोश विलक्षणः। एकेनैव शब्देन, एकेनैव पदेन भगवत्पादैः सिद्धं कृतं वा सिद्धं कुर्वन्ति, सिद्ध्यन्ति। स्वयं ज्योतिः प्रथमं विशेषणं, पंचकोश विलक्षणः इति द्वितीयं विलक्षणं। तृतीयं विलक्षणं वर्तते अवस्थात्रय साक्षी। तिस्रः अवस्थाः सन्ति, जाग्रदवस्था, स्वप्नावस्था, निद्रावस्था। एताभ्यः अवस्थाभ्यः अपि अयम् आत्मा भिन्नः। पश्चात् त्रीणि विशेषणानि अस्माभिः ज्ञातानि। प्रथमं विशेषणं वर्तते स्वयं प्रकाशितः, द्वितीयं विशेषणमस्ति पंचकोशविलक्षणः, तृतीयं विशेषणमस्ति अवस्थात्रय साक्षी।
इदानीं चतुर्थं विशेषणं वर्तते निर्विकारः। आत्मा निर्विकारः अस्ति। निर्गतः विकारः यस्मात् सः निर्विकारः। एतादृशः अयम् आत्मा निर्विकारः। निर्विकार शब्दस्य एकः अर्थः भवति अपरिवर्तनशीलः। आत्मनि कदापि परिवर्तनं नागच्छति। शरीरे षड्विधं परिवर्तनं दृश्यते। वेदांत परंपरायां शास्त्र परंपरायां तदर्थम् एकः शब्दः प्रयुक्तः वर्तते षड्भाव विकाराः। अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भाव विकाराः। यदस्माभिः नेत्राभ्यां यत् शरीरम् अवलोक्यते तत् शरीरम् अस्ति स्थूल शरीरम्। स्थूल शरीरे इमानि परिवर्तनानि भवन्ति। एते षड्भाव विकाराः समये समये अस्माभिः अवलोक्यन्ते। किन्तु आत्मा निर्विकारः अस्ति, अपरिवर्तनशीलः अस्ति। तत्र परिवर्तनं नागच्छति। बाल्यावस्थायां शरीरे आत्मनः यत् स्वरूपम् अस्ति तदेव स्वरूपं वृद्धावस्थायामपि भवति। एकस्मिन् मनुष्य जन्मनि यद् आत्मनः स्वरूपम् अस्ति तदेव आत्मनः स्वरूपं पुनः द्वितीय जन्मनि अपि तथैव भवति। पिपीलिकायाः शरीरे आत्मा निर्विकारः अस्ति चेत् गजस्य शरीरे अपि आत्मा तादृशः एव निर्विकारः अस्ति। तर्कसंग्रहे उक्तं वर्तते यत् प्रतिशरीरं भिन्नः, किन्तु तस्य स्वरूपं यदस्ति तत् समानम् अस्ति। प्रतिशरीरम् आत्मा भवति। शरीराणि भिन्नानि भिन्नानि सन्ति, किन्तु तस्मिन् शरीरे स्थितः यः आत्मा अस्ति स तु सदा सर्वदा एकस्मिन्नेव स्वरूपे भवति, एकस्यामेव अवस्थायां भवति, अपरिवर्तनशीलः अस्ति। अतः आत्मनः एकं विशेषणं वर्तते निर्विकारी वा निर्विकारः आत्मा। अपरः शब्दः अस्ति निरञ्जनः। निरञ्जनः बहु महत्वपूर्ण अयं शब्दः। इदमपि एकं विशेषणं वर्तते आत्मनः। कीदृशः अयम् आत्मा? तर्हि अत्र उक्तमस्ति निरञ्जनः। निरञ्जन शब्दस्य द्वौ अर्थौ भवतः। निर्मलः, दोषरहितः। निर्गतः मलः यस्मात् सः निर्मलः। आत्मनि दोषाः न सन्ति। आत्मनि दोषाः न सन्ति। कारणम् आत्मा किमपि न करोति। मनः करोति, बुद्धिः प्रेरयति, शरीरं करोति, ज्ञानेन्द्रियैः भवति। तत्र पंचकोशाः समये समये भवन्ति, पंच ज्ञानेन्द्रियाणि भवन्ति, पंच कर्मेन्द्रियाणि भवन्ति, पंच विषयाः भवन्ति वा पंच तन्मात्राणि भवन्ति, पंच महाभूतैः भवति, किन्तु आत्मा केवलं पश्यति। निरञ्जनः अस्ति, निर्मलः अस्ति, दोषरहितः अस्ति। आत्मनि दोषाः न सन्ति। कथनस्य इदं बीजम्। आत्मनि दोषाः न सन्ति। तर्हि प्रश्नः भवति, दोषाः कुत्र विराजन्ते? कुत्र भवन्ति दोषाः? बुद्धौ, मनसि। आत्मा तु निरञ्जनः अस्ति। बहु महत्वपूर्णः अयं शब्दः वर्तते। अध्यात्म परम्परायाम् अयं शब्दः महत्वपूर्णः अस्ति। निरञ्जनः, निराकारः, निर्विकल्पः। तर्हि अत्र इदमपि एकं विशेषणं वर्तते आत्मनः, यद् अयं निरञ्जनः अस्ति।
केनापि रंजितः नास्ति, धूलिधूसरितः नास्ति, केनापि प्रभावितः नास्ति, केनापि लेपितः नास्ति, तादृशः अयं स्वस्मिन् एव भवति। यच्चाप्नोति यदा दत्ते यच्चाप्ति विषयानिह यच्चास्य संततो भावः तस्मादात्मेति कीर्त्यते इति आत्मनः एकं लक्षणं वायुपुराणे भगवता वेदव्यासेन प्रदत्तं वर्तते। तत्र इदम् एकं ज्ञातुं शक्यते, इदमपि एकं विशेषणं वर्तते आत्मनः, यद् विशेषणमस्ति निरञ्जनः। अपरम् एकं विशेषणम् अत्र प्रदत्तमस्ति सदानन्दः। आत्मा सदा सर्वदा आनन्दावस्थायां भवति। सदानन्दः नित्य आनन्दस्वरूपः आत्मा अस्ति। सुखं दुःखं रागः द्वेषः एते सर्वेपि द्वन्द्वाः आत्मनि न तिष्ठन्ति, मनसि तिष्ठन्ति, बुद्ध्यां वा भवन्ति, किन्तु आत्मनि न भवति। अयं दोषः आत्मनः नास्ति, आत्मनि न भवति इति कृत्वा अयं सदानन्दः। कस्यचित् नाम भवति सदानन्दः, यदि नाम अस्ति सदानन्दः, किन्तु यदि आनन्दः सदा सर्वदा नास्ति चेत् नाम्ना किम्? किन्तु कस्यचित् नाम नास्ति सदानन्दः, किन्तु सदा सर्वदा सः आनन्दावस्थायां भवति चेत् वास्तविकरूपेण सः सदानन्दः अस्ति। अत्र सदा इति अव्ययपदम् अस्ति। आनन्द शब्दः अकारान्त पुल्लिङ्गः वर्तते। आनन्दः तर्हि सदानन्दः इति एकं विशेषणं प्रदत्तं वर्तते। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचन। सदानन्दे भवति यः मनुष्यः सदानन्दे भवति तस्य एकं विशेषणम् एकं लक्षणमस्ति, सः न बिभेति। केभ्यः अपि न बिभेति, कस्मादपि न बिभेति इति न, केभ्यः अपि न बिभेति, काभ्यः अपि न बिभेति, केभ्यः अपि न बिभेति। पुल्लिंग शब्द किम शब्द पुल्लिंगस्य पंचमी बहुवचनं, स्त्रीलिंग किम शब्दस्य पंचमी बहुवचनं, किम नपुंसकलिंग शब्दस्य पंचमी बहुवचनम् इति कृत्वा केभ्यः काभ्यः केभ्यः अपि न बिभेति। निर्भयः भवति, अभयत्वं प्राप्नोति। यदा मनुष्यः सदानन्दः भवति आत्मा न बिभेति, आत्मा न बिभेति, सः सदानन्दः अस्ति, सदा सर्वदा आनन्दे अस्ति। सविघ्नेयः स्वात्मत्वेन विपश्चिता। अत्र विपश्चित् शब्दः अस्ति, तस्य तृतीय एकवचनं वर्तते विपश्चिता। विपश्चित् नाम विद्वान् ज्ञानी मनुष्यः। विशेषेण शास्त्रोपासना येन कृता वर्तते सः विपश्चित्। तर्हि विदुषा ज्ञानिना पंडितेन महापुरुषेण अयम् एव आत्मा अस्ति इति सः विज्ञेयः। आत्मा विज्ञेयः, विशेषतया ज्ञातुं योग्यः इति विज्ञेयः। यदि किमपि तत्त्वं ज्ञेयमस्ति चेत् तत् तत्त्वमस्ति आत्मतत्त्वम्। अन्येषामपि तत्त्वानां ज्ञानम् आवश्यकमस्ति, किन्तु अन्ततो गत्वा परिणतिः भवति एकस्मिन्नेव स्थाने। एकस्मिन्नेव स्थाने नाम कुत्र? तर्हि आत्मतत्त्वविषये एव प्रवृत्तिः कर्तव्या। इदमेकम् आत्मतत्त्वम् एव ज्ञेयम् अस्ति, अन्यत् किमपि ज्ञेयं नास्ति, ज्ञातुं योग्यं नास्ति। स विज्ञेयः। अत्र ज्ञेयम् अस्ति इति न, विशेषतया इदमेव एकं ज्ञेयं तत्त्वमस्ति इति विज्ञेयः। विज्ञेयः अपि आत्मनः एकं विशेषणं प्रदत्तं वर्तते। आत्मा विज्ञेयः, विशेषतया ज्ञातुं योग्यः इति आत्मा। स्वात्मत्वेन विपश्चिता। स्वात्मत्वेन स्व आत्मस्वरूपेणैव
ज्ञातुं शक्यते। तर्हि प्रश्नः भवति, आत्मतत्त्वविषये एव सर्वैः ज्ञेयमस्ति, तर्हि किमर्थं सर्वे तस्मिन् विषये न जानन्ति? तत्र कारणमस्ति जीवः। महत्वपूर्णः विषयः। इदानीं पुनरेकवारं वयं सावधानेन शृण्मः। तत्र कारणभूतं तत्त्वमस्ति जीवः। श्वेताश्वेतरोपनिषदि जीवशब्दस्य लक्षणं प्रदत्तं वर्तते। बालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवस्य विज्ञेयः स चानन्त्याय कल्पते इति श्वेताश्वेतरोपनिषदि उक्तमस्ति। कः जीवः, कः आत्मा, किं शरीरं, किं सूक्ष्म शरीरं, किं स्थूल शरीरं, किं कारण शरीरं, कानि ज्ञानेन्द्रियाणि, कानि कर्मेन्द्रियाणि, कानि पंच तन्मात्राणि, के पंच विषयाः, कानि तन्मात्राणि, के पंचकोशाः, का बुद्धिः, किं मनः, किं चित्तं, कः अहङ्कारः, सर्वेषामपि लक्षणं प्रदत्तं वर्तते। शब्दाः कुत्रचित् कुत्रचित् भिन्नाः सन्ति, किन्तु भावदृष्ट्या तु तत्र सर्वेषामपि तत्त्वानां लक्षणं समानमेव वर्तते। यथा मनसः लक्षणं प्रदत्तमस्ति यत् संशयात्मकं मनः, निर्णयात्मिका बुद्धिः, तर्हि कुत्रचित् निर्णयात्मिका बुद्धिः इति लिखितं वर्तते, कुत्रचित् निश्चयात्मिका बुद्धिः इति लिखितमस्ति। तर्हि अन्ततो गत्वा शब्दाः भिन्नाः सन्ति, किन्तु कथनस्य तात्पर्यम् एकमेव वर्तते। यस्मिन् कस्मिन्नपि शास्त्रे अस्माकं प्रवेशः वर्तते, तत्र येषां तत्त्वानां चर्चा कृता वर्तते तत्र समानतया एव कुत्रचिदपि वदतो व्याघात नास्ति। यद् इदानीम् एतस्य तत्त्वस्य अत्र लक्षणम् इत्थं वर्तते, अत्र लक्षणम् इत्थम् अस्ति। यथा पृथिव्याः लक्षणं प्रदत्तमस्ति, तत्र गन्धवती पृथ्वी। तर्हि अन्यस्मिन् कस्मिंश्चित् ग्रन्थे पृथिव्याः लक्षणम् एतस्मात् भिन्नं प्रदत्तं स्यात्, एतादृशं नास्ति। शब्दाः भिन्नाः भवन्ति, किन्तु लक्षणस्य यत् तात्पर्यमस्ति तत्तु समानतया एव गच्छति। तर्हि अस्माकं प्रश्नः अस्ति, अस्माकं जिज्ञासा अस्ति, सर्वेपि मनुष्याः किमर्थम् आत्मतत्त्वं न जानन्ति? यद् आत्मतत्त्वम् एव ज्ञेयमस्ति इति सर्वे जानन्ति, किन्तु तथापि सर्वे न जानन्ति एतदपि सत्यमस्ति। तर्हि किमर्थं न जानन्ति? तर्हि तत्र कारणभूतं तत्त्वमस्ति जीवः। तर्हि प्रश्नः भवति, किमर्थं तत्र कारणभूतं तत्त्वं जीवः? ब्रह्मणः एव अंशः अस्ति जीवः। भगवान् भगवद्गीतायां कथयति, ममैवांशो जीवलोके जीवभूतः सनातनः। परमात्मनः अंशः अस्ति जीवः, किन्तु ब्रह्मतत्त्वमस्ति, तद् ब्रह्मतत्त्वमस्ति मायाश्रितं। मायाश्रितं ब्रह्मतत्त्वं भवति। माया यस्य तत्त्वस्य आश्रयं स्वीकरोति तत् तत्त्वं ब्रह्मतत्त्वम्। माया उपाधिसन् ब्रह्म इति लिखितं वर्तते। तर्हि जीवः कः? तर्हि अविद्याश्रितः जीवः। यावत् कालपर्यन्तं मनुष्यः दृढतया ज्ञातुं न शक्नोति यद् अहम् एव परमात्मनः अंशः अस्मि, तावत् कालपर्यन्तं जीवः अविद्यया सह वर्तते इति कृत्वा जीवसंज्ञां प्राप्नोति, जीवोपाधिं प्राप्नोति। यथा भगवत्पादैः उक्तमस्ति, किमुक्तमस्ति? ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। अयं जीवः एव ब्रह्म अस्ति, न अपरः, अन्यः नास्ति। अविद्यया अज्ञानेन एव जीवसंज्ञां प्राप्नोति।
यद इदम अज्ञानम यदा इयम अविद्या नष्टा भवति तदानीम एव सह जीवः पुनः आत्मनि स्थिरः भवति एवं च आत्मतत्त्वबोधेन स बोधितः भवति। अत्र इदमेव कथनस्य बीजं वर्तते यद् अयम् आत्मा ज्ञेयः अयम् आत्मा विज्ञेयः। तर्हि आत्मबोधस्तु सर्वेभ्यः अस्ति, किन्तु सर्वेपि आत्मवन्तः सन्ति, किन्तु सर्वेपि आत्मज्ञाः न सन्ति। सर्वेपि आत्मवन्तः सन्ति, आत्मा सर्वेषु वर्तते, किन्तु कीदृशोऽयम् आत्मा इति आत्मनः ज्ञानं सर्वेषु न भवति। यमेवैष वृणुते स तेन लभ्यः। परमात्मा यस्य चयनं करोति यं वृणुते स एव ज्ञातुं शक्नोति इति कृत्वा कदाचित् अस्मासु अपि इयमेव परमात्मनः कृपा वर्तते यत् जगति संसारे बहवः जीवाः सन्ति, किन्तु विवेकचूडामणिं श्रुत्वा तत्त्वबोधं श्रुत्वा आत्मबोधं श्रुत्वा भगवत्पादानां ये दार्शनिकग्रन्थाः सन्ति तान् दार्शनिकग्रन्थान् पठित्वा श्रुत्वा महापुरुषाणाम् आश्रयं च कृत्वा शनैः शनैः ते एव जीवाः आत्मतत्त्वं ज्ञातुं प्रभवन्ति येषां चयनं स्वयं परमात्मना कृतं वर्तते। एवं च एतस्मिन् मार्गे येषां प्रवृत्तिः अस्ति, एतस्मिन् मार्गे येषां प्रवृत्तिः वर्तते ते एव सतरति सतरति इति लिखितं वर्तते। यः आत्मतत्त्वं जानाति सः तरति सतरति इति वारद्वयं लिखितम्। उपनिषत्सु आगच्छति इदं वाक्यं सतरति सतरति। तर्हि स्वात्मत्वेन विपश्चिता इति उक्तं वर्तते। परमात्मा यस्मिन् कृपावृष्टिं करोति स एव आत्मतत्त्वं ज्ञातुं शक्नोति। कारणम् आत्मा परमात्मा इत्यत्र परम आत्मा परमात्मना कृपा क्रियते चेत् आत्मना आत्मज्ञानं प्राप्तुं शक्यते। भवतु आत्मा तु ज्ञानेन युक्तः एव अस्ति, किन्तु तत्र अस्माकं दृष्टिः स्थिरा भवति। आदीनं वयं व्यवहारं कुर्मः, अस्माकं प्रपञ्चे अस्माकं व्यवहारात्मिका स्थितिः भवति, तर्हि तस्मिन् व्यवहारे कुत्र कुत्र अस्माकं दृष्टिः स्थिरा भवति, यत्र यत्र अस्माकं दृष्टिः स्थिरा भवति तत् सर्वमपि प्रतिबिम्बरूपेण कदाचित् पुनः स्थिरं भवति अस्माकं चेतसि। तद्वत् निखिले संसारे सम्पूर्णेऽस्मिन् शरीरे विविधानि अंगानि सन्ति, किन्तु तेषु अंगेषु यद् अंगीभूतं तत्त्वम् अस्ति तस्मिन् तत्त्वे यदा अस्माकं दृष्टिः स्थिरा भवति तदानीं कोऽयमात्मा इति ज्ञातुं शक्यते। पंचविंशति तत्त्वज्ञो यत्र तत्राश्रमे वसन् जटीमुण्डी शिखी वापि मुच्यते नात्र संशयः इति उक्तं वर्तते। तर्हि तत्र पंचविंशति तत्त्वानि निर्दिष्टानि सन्ति, किन्तु तेषु तत्त्वेषु यदा आत्मतत्त्वं ज्ञातुम् अस्माकं जिज्ञासा भवति तदानीं सा यात्रा पूर्णा भवति, तावत्पर्यन्तं न। अन्यानि यानि तत्त्वानि सन्ति तानि तत्त्वानि एकवारम् एव ज्ञात्वा अग्रे गन्तव्यमस्ति, किन्तु आत्मतत्त्वमपि एकवारमेव ज्ञेयमस्ति, किन्तु तद् ज्ञात्वा पुनः तत्र स्थिरता अपेक्षते। विविधानि तत्त्वानि ज्ञातानि, यस्य तत्त्वस्य ज्ञानं प्राप्तुं वयम् उपविशामः तस्मिन् समये अस्माकं तत्रापि आसनं स्थिरम् अपेक्षते। यत् किं मनः, इदानीम् अहं मनसा मनविषये श्रोतुम् इच्छामि,
पुनश्च सः शृणोति, कश्चिद् वदति मनसः स्वरूपं किमिति। तर्हि तत्रापि ध्यानपूर्वकं तत् श्रोतव्यं भवति, तत् श्रुतं। पश्चात् पुनः आसन परिवर्तनं, पश्चात् का बुद्धिः इत्यस्मिन् विषये ज्ञातुं वयम् उपविष्टाः, तत्रापि अस्माकम् आसनं स्थिरं कर्तव्यम्। किन्तु अन्येषां तत्त्वानां ज्ञाने आसन परिवर्तनं कर्तव्यं भवति, किन्तु यदा आत्मतत्त्वस्य ज्ञानं प्राप्तुम् उपविशामः, पश्चात् तद् आसनं तत्रैव स्थिरं कर्तव्यं भवति, स्थिरं सुखमासनं तत्र कर्तव्यम्। अर्थात् अन्ततो गत्वा अस्माभिः आत्मनः सन्निधौ एव स्थेयं वर्तते। सन्निधिः प्राप्तव्या वर्तते वा सन्निधिः प्राप्तव्यः अस्ति आत्मनः। एकवारम् आत्मतत्त्वं ज्ञातं, पश्चात् ज्ञातुम् आवश्यकता नास्ति इति न, प्रतिदिनं तस्य चिन्तनं मननं कर्तव्यं भवति। एकं महत्वपूर्णं वचनं सावधानेन श्रोतव्यम्। यथा शरीरं स्थिरं कर्तुम् एकः उपायः शास्त्रेषु निर्दिष्टः वर्तते, प्राणायामः। प्राणायामः आसनं स्थिरं कर्तव्यमस्ति चेदपि प्राणायामः उक्तं वर्तते। प्राणायामः कर्तव्यः इति उक्तमस्ति। जितासनो जितश्वासो जितसंगो जितेन्द्रियः स्थूले भगवतो रूपे मनस्सन्धारये धिया इति श्रीमद्भागवत महापुराणे 2 स्कन्धे प्रोक्तमस्ति। यदि आसनं विजित्य स्थेयमस्ति चेत् प्राणायामः 2 सोपानमस्ति। तर्हि प्राणायामे 3 प्रकाराः सन्ति, पूरकः, कुम्भकः, रेचकः। नासिकया त्रिविधः प्राणायामः भवति। तद्वत् शरीरं स्थिरं कर्तुं यथा प्राणायामः अस्ति, तद्वत् मनः स्थिरं कर्तुं वा बुद्धिं स्थिरां कर्तुं वा आत्मतत्त्वं ज्ञातुं यदा आसनं स्थिरं कर्तव्यमस्ति, तस्मिन् समयेपि एकः प्राणायामः अस्ति, चिन्तनं मननं निदिध्यासनम् इति। पूरक कुंभक रेचक इति 3 प्राणायामाः सन्ति। तद्वत् चिन्तनं मननं निदिध्यासनम् इदमपि प्राणायाम तत्त्वमेव वर्तते। अयमपि प्राणायामः, किन्तु मनसः बुद्ध्याः आत्मनः तत्त्वं ज्ञातुं यदा स्थिरासनं प्राप्तव्यमस्ति, तदानीम् एतस्य प्राणायामस्य आवश्यकता भवति। यथा पूरक कुंभक रेचक इति 3 प्राणायामाः प्रतिदिनं सन्ध्यायां वा उपासनायां वा साधनायाम् अस्माभिः क्रियन्ते, तद्वत् अध्यात्म परंपरायां ज्ञान परंपरायां आत्मतत्त्वं ज्ञातुं यदा वयम् उपविशामः, तस्मिन् समयेपि चिन्तनस्य एकः प्राणायामः, मननस्य 2 प्राणायामः एवं च निदिध्यासनस्य 3 प्राणायामः अपि प्रतिदिनं कर्तव्यं भवति। अयमपि एकः प्राणायामः अस्ति। अध्यात्ममार्गे येषां प्रवृत्तिः वर्तते, तैः एतेषां 3 प्राणायामानाम् आश्रयः कर्तव्यः भवति इति उक्तं वर्तते। तर्हि मनसः पूरक कुंभक रेचक रूपेणैव चिन्तनं मननं निदिध्यासनम् अस्ति इति कथनस्य बीजम्, कथनस्य तात्पर्यम्। तर्हि अत्र अयम् आत्मा पञ्चकोशविलक्षणः अस्ति इति विपश्चिता विज्ञेयः इति अत्र उक्तं वर्तते। कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। धन्यवाद पुरस्सरम् एतस्य सत्रस्य अस्माभिः समापनं विधीयते। 2 श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्य पूर्णं कुर्मः। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।